विरुध्य भारतस्य निर्णायक प्रहारः। प्रधानमन्त्रिणा मोदिना विहिता कोविड सूच्यौषध वितरण अभियानस्य शुभारम्भः। प्रधानमन्त्री नरेन्द्र मोदी अद्य वीडियो कॉन्फ्रेंसिंग इति दृश्यश्रव्य माध्यमेन 8 रेलयानानां प्रचालनाय हरितध्वज प्रदर्शनपूर्वकं प्रस्थापन अनुमति प्रदास्यति। इमानि रेलयानानि देशस्य विभिन्न भागैः साकं केवडिया स्थितं स्टैच्यू ऑफ यूनिटी इति ऐक्यमूर्तिं संयोजयिष्यति। स्टार्टअप इंडिया प्रकल्पस्य 5 वर्षपूर्त्यवसरे समायोजितम् अन्ताराष्ट्रिय सम्मेलनं प्रारब्धम्। प्रधानमन्त्रिणा मोदिना सम्बोधितं। प्रोक्तं च यत् अस्माकं स्टार्टअप प्रकल्पाः भविष्यत्काले भविष्यन्ति प्रभावशालिनः। गोवायां प्रारब्धः एशिया महाद्वीपस्य बृहत्तम प्राचीनतम चलचित्र महोत्सव इफ्फी। सूचना प्रसारण मंत्री प्रकाश जावडेकरः अस्य महोत्सवस्य प्रारम्भम् अकरोत्। ब्रिस्बेन क्रीडाङ्गणे क्रिकेट निकष स्पर्धा श्रृंखलायाः चतुर्थ द्वन्द्वम्। द्वितीय दिनेपि वर्षाकारणेन क्रीडा अवरुद्धा। अभिवादये, अहमस्मि हेमलता। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य वीडियो कॉन्फ्रेंसिंग इति दृश्यश्रव्य माध्यमेन 8 रेलयानानां प्रचालनाय हरितध्वज प्रदर्शनपूर्वकं प्रस्थानानुमतिं प्रदास्यति। इमानि रेलयानानि देशस्य विभिन्न भागैः साकं केवडिया स्थितं स्टैच्यू ऑफ यूनिटी इति ऐक्यमूर्तिं संयोजयिष्यन्ति। अहमदाबादतः केवडिया पर्यन्तम् अद्य प्रभृति प्रचल्यमानस्य जनशताब्दी एक्सप्रेस रेलयानस्य विस्टाडम कोच इति पेटिकायाः चित्रं प्रधानमन्त्री नरेन्द्र मोदी निज ट्विटर सञ्जाले प्रख्यापितवान्। प्रधानमन्त्री गुजराते रेल विभागस्य भूरि अन्य परियोजनानामपि उद्घाटनं करिष्यति। अत्रावसरे केन्द्रीय रेलमन्त्री गुजरातस्य मुख्यमन्त्री चापि उपस्थास्यतः। प्रधानमन्त्री दाभोई चन्दोद ब्रॉडगेज रेलमार्ग पट्टिकायाः चन्दोद केवडिया नवीन ब्रॉडगेज रेलमार्ग पट्टिकायाः नवविद्युतीकृत प्रतापनगर केवडिया खण्डस्य दाभोई चन्दोद इत्यस्य च केवडियायां रेल स्थासन भवनानाम् उद्घाटनं करिष्यति। एतेषु भवनेषु विहित स्थापत्य कलासु स्थानीय विशिष्टताः समावेशिताः सन्ति। आधुनिक यात्री सुविधाः प्रकल्पिताः सन्ति। केवडिया रेल स्थासनं भारतस्य तादृशं प्रथमं स्थासनं भविष्यति यस्मै ग्रीन बिल्डिंग इति हरित भवनस्य प्रमाणपत्रं प्राप्तम् अस्ति। प्रधानमन्त्री नरेन्द्र मोदी प्रत्यपादयत् यत् भारतस्य कोविड सूच्यौषध वितरण अभियानं मानवीय सिद्धान्तेषु आधारितमस्ति। असौ प्रावोचत् यत् अस्मिन् अभियाने तेभ्यः प्राथमिकता प्रदास्यते येभ्यः संक्रमण संकटम् अधिकं नास्ति। ह्यः निखिल विश्वस्य बृहत्तम कोविड सूच्यौषध वितरण अभियानस्य शुभारम्भं कुर्वता श्रीमोदिना प्रोक्तं यत् कोविड सूच्यौषध वितरणं तेभ्यः करिष्यते ये आधिक्येन आवश्यकताकुलाः सन्ति। श्रीमोदिना प्रोदितं यत् कोविड सूच्यौषध वितरण अभियानस्य प्रथमे चरणे 3 कोटि जनेभ्यः एव सूच्यौषध वितरणं विधास्यते। द्वितीये चरणे च 30 कोटिकेभ्यः जनेभ्यः कोविड सूच्यौषध वितरणं करिष्यते। प्रधानमन्त्री कोविड सूच्यौषध निर्माण दक्षान् वैज्ञानिकान् प्राशंसत्। असौ निगदितं यत् इयताव अल्पेन समयेन देशे कोविड सूच्यौषध द्वयस्य निर्माणं गर्वास्पदमस्ति। प्रधानमन्त्रिणा भणितं यत् भारते निर्मित सूच्यौषधं वैदेशिक सूच्यौषधस्य अपेक्षया अल्पमूल्ययुतमस्ति, किन्तु तस्य गुणवत्तायां नैयून्यं नास्ति। असौ एतदपि न्यगादीत् यत् सूच्यौषधस्य वारद्वयं स्वीकरणम् आवश्यकमस्ति। वारद्वयस्य मध्ये च
आन्तर्मयी आवश्यकम् अस्ति। सूच्यौषधस्य द्वितीयवारं स्वीकरणानन्तरं सप्ताहद्वयाभ्यन्तरे एव प्रतिरक्षकक्षमता विकसिता भविष्यति। प्रधानमन्त्रिणा औषधेन साकं काठोर्यमिति मन्त्रोऽपि प्रदत्तः। अमुना जनाः अध्यर्थिताः यत् ते प्रथमवारं सूच्यौषध स्वीकरणानन्तरं मुखावरकसन्धारणे सुरक्षितदौर्यसंस्थापने च अनवधानतां न कुर्युः। श्री मोदी प्रावोचत् यत् भारतम् आत्मविश्वासेन आत्मनिर्भरतया च साकं कोविड महामार्याः साम्मुख्यम् अकरोत्। महामारीकाले स्वास्थ्यकर्मिणां संक्रमण संकटापन्नानाम् अन्येषां च कर्मकराणाम् उल्लेखसमये असौ भावुको अपि जातः। अमुना प्रोक्तं यत् महामारी नियन्त्रणे भारतस्य निखिले विश्वे प्रशंसा जायते। स्वास्थ्यमन्त्री डॉक्टर हर्षवर्धनोऽपि दिल्ल्याः एम्स इति अखिल भारतीय आयुर्विज्ञान संस्थानस्य सूच्यौषध वितरण अभियान कार्यक्रमे सम्मिलितो अभवत्। अत्रावसरे डॉक्टर हर्षवर्धनः प्रावोचत् यत् देशस्य जनानां सहभागितया कोविड संक्रमणं विरुध्य प्रवर्तितयुद्धे वयं सफलिष्यामः। समग्रे अपि देशे युगपदेव 1,50,300 केन्द्रेषु कोविड सूच्यौषध वितरणम् आरब्धम्। अस्मिन् प्रसंगे सर्वादौ एम्स इति संस्थाने एकस्मै स्वच्छता कर्मकराय मनीष कुमाराय सूच्यौषधं प्रदत्तम्। ततः संस्थानस्य निदेशकेन डॉक्टर रणदीप गुलेरिया इत्यमुना नीति आयोगस्य सदस्येन डॉक्टर विनोद पॉलेनापि सूच्यौषधं स्वीकृतम्। अत्रावसरे डॉक्टर हर्षवर्धनः प्रावोचत् यत् देशस्य जनानां सहभागितया कोविड संक्रमणं विरुध्य प्रवर्तितयुद्धे वयं सफलिष्यामः। निश्चित रूप से हम सब के लिए कोविड के खिलाफ जंग में एक संजीवनी के रूप में देश में प्रस्तुत की गई है और कोविड के खिलाफ जो लड़ाई सफलता की दिशा में धीरे धीरे आगे बढ़ रही थी, उस लड़ाई के कदम सफलता की ओर और तेजी से आगे बढ़ेंगे। भारत ऑस्ट्रेलिययोः मध्ये ब्रिस्बेन क्रीडाङ्गणे क्रीड्यमानस्य चतुर्थ क्रिकेट निकषद्वन्द्वस्य द्वितीये दिने भारतेन क्रिकेट द्वयस्य हानौ 62 धावनाङ्काः समर्जिताः आसन्। वर्षाकारणेन क्रीडामध्ये एव अवरुद्धा जाता। तदानीं दलनायकः रहाणेः धावनाङ्कद्वये पुजारा च धावनाङ्काष्टके क्रीड्यमानौ आस्ताम्। रोहित शर्मा 44 धावनाङ्कान्, शुभम गिलश्च 7 धावनाङ्कान् समर्ज्य क्रीडायाः बहिर्भूतौ। भारतं साम्प्रतमपि ऑस्ट्रेलिया दलतः 7,300 धावनाङ्कैः पश्चवर्ति। दूरदर्शन परिवाराय गर्वस्य क्षणः। प्रधानमन्त्रिणा दूरदर्शने विशेष धारावाहिक कार्यक्रमस्य स्टार्टअप चैंपियंस इत्यस्य प्रसारणम् अपि शुभारम्भः विहितः, यत्र भारते स्टार्टअप प्रकल्पस्य संकल्पं निष्ठां च प्रदर्शयिष्यन्ते, येन अन्ये अपि प्रेरिताः भवेयुः। प्रधानमंत्री नरेंद्र मोदी ह्यः देशे उद्यमिता प्रवर्धनार्थं स्टार्टअप इति प्रकल्प विकासाय च 1,000 कोटि रूप्यकाणां स्टार्टअप इंडिया सीड फंड इति राशिः उद्घोषयत्। स्टार्टअप्स इंडिया इत्यस्य प्रारम्भाख्ये अन्ताराष्ट्रिय सम्मेलने स्टार्टअप्स इति प्रकल्पैः साकं सम्भाषणानन्तरं श्रीमोदी प्रावोचत् यत् उद्यमी जनेभ्यः प्रारम्भिके क्षणे धनस्य सारल्येन उपपादनम् आवश्यकम्। असौ प्रोक्तवान् यत् अशेषेऽपि देशे 1,40,000 स्टार्टअप कल्पकाः अस्मिन् अभियाने संयुक्ता सन्ति, येषु 7,500 मिताः जनाः IT क्षेत्रीयाः, 600,300 जनाश्च स्वास्थ्य क्षेत्रीयाः सन्ति। श्रीमोदी प्रावोचत् यत् कृषिक्षेत्रे अपि सहस्राधिकाः स्टार्टअप कल्पकाः कार्यं कुर्वन्तो वर्तन्ते। प्रधानमन्त्री प्रोक्तवान् यत् स्टार्टअप प्रकल्पे देशस्य भविष्य परिवर्तनस्य क्षमता निगूढा अस्ति। स्टार्टअप इंडिया इत्यस्य अन्ताराष्ट्रिय सम्मेलनावसरे ह्यः स्टार्टअप
उद्यमिजनैः साकं वीडियो कॉन्फ्रेंसिंग इति माध्यमेन सम्भाषणम् अवसरे श्रीमोदी उक्तवान् यत् स्टार्टअप्स प्रकल्पे यदात्मविश्वासः दृश्यते तत्र न कापि न्यूनता भवेत्। प्रधानमन्त्री प्रत्यपादयत् यत् शताब्दोऽयं सञ्जालीय क्रान्तेः नूतन आविष्काराणां च वर्तते। शताब्दोऽयं एशिया महाद्वीपीय शताब्दोऽपि प्रकथ्यते। असौ भणितवान् यत् सम्प्रति अस्य आवश्यकता वर्तते यत् भविष्यकालिक नूतन प्रविधयः एशिया महाद्वीपस्य प्रयोगशालाभ्यः प्रकटिताः भवेयुः। भावि उद्यमिनश्च अतः एव प्रादुर्भवेयुः। स्टार्टअप प्रकल्पस्य 5 वर्षपूर्त्यवसरे प्रधानमन्त्री इवोल्यूशन ऑफ स्टार्टअप इंडिया इत्याख्यमेकं पुस्तकमपि व्यमोचयत्। अमुना दूरदर्शने विशेष धारावाहिकं कार्यक्रमस्य स्टार्टअप चैंपियंस इत्यस्य प्रसारणमस्यापि शुभारम्भः विहितः, यत्र भारते स्टार्टअप प्रकल्पस्य संकल्पं निष्ठां च प्रदर्शयिष्यते। केंद्रीय गृहमंत्री अमित शाह कर्णाटकस्य 2 दिवसीय यात्रायामस्ति। यात्रायाः प्रथमे दिवसे ह्यः अमुना बेलगावी जनपदे एकः कार्यक्रमः संबोधितः। अमित शाह प्रत्यपादयत् यत् वयं कोरोना नियंत्रण युद्धस्य अन्तिमचरणे वर्तामहे, एतद्धि प्रसन्नतायाः विषयो वर्तते। शाहेन शिमोगा जनपदे रैपिड एक्शन फोर्स इति द्रुतकार्यबलस्य एकस्य नूतन परिसरस्य आधारशिलापि स्थापिता। असौ प्रोक्तवान् यत् प्रधानमन्त्रिणः मोदिनः नेतृत्वे आरक्षिबलस्य आधुनिकीकरणे सर्वाधिकं ध्यानं प्रदत्तमस्ति। गोवायां प्रारब्धः एशिया महाद्वीपस्य बृहत्तम प्राचीनतम चलचित्र महोत्सव इफ्फी सूचना प्रसारण मंत्री प्रकाश जावडेकरः अस्य महोत्सवस्य प्रारम्भम् अकरोत्। 16 दिनांकतः 24 तिथि पर्यन्तम् आयोज्यमानः चलचित्र समारोहः प्रजाति माध्यमेन हाइब्रिड इति पटले समायोजितम्। जनाः इदं संयुक्त सेवा रूपेण अन्तर्जालीय माध्यमेन अपि द्रष्टुं शक्नुवन्ति। समारोहस्य प्रारम्भः सञ्जातः थॉमस विंटरबर्ग इत्यस्य अनदर डे इत्याख्यस्य चलचित्रेण। अस्मिन् वर्षे केन्द्रबिन्दुरूपेण बांग्लादेशः अस्य समारोहस्य भागः वर्तते। बांग्लादेशस्य सर्वोत्तम चलचित्राणां सन्निवेशः अत्र वर्तते। प्रिय प्रेक्षकाः, वार्तावली इति कार्यक्रमम् अद्य प्रभाते 11:30 वादने डीडी न्यूज़ वाहिन्या भवन्तः द्रष्टुं पारयन्ति। दानं यथाशक्ति कृतज्ञता च नास्ति उद्यम समो बन्धुः। आत्मनिर्भर भारतस्य नास्ति उद्यम समो बन्धुः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः। विश्वस्मिन् विश्वे सर्वतो बृहत् कोरोना रोधिसूच्यौषध प्रयोगाभियानं प्रधानमन्त्रिणा नरेन्द्र मोदिना भारतेस्ते समारब्धम्। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।